श्रीगणेशाय नमः। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः दरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भगवत्सल त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिभग्रदुराराग्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तुति च धरासुतं महन्तीं श्रियमाप्नोति यपरो धनदो युवाम् श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्।